अथ सप्तश्लोकी मतदान गीता संजय उवाच निर्वाचन से वेलाया मतदनोपयोगितातदाताच मधुसूदन श्री उवाच यदा यदा हि राष्ट्रेऽस्मिन् निर्वाचन विधीयते निर्वोढुम् निज तदा मतम् प्रधीयताम् लोकतन्त्रस्य सङ्ग्रामे ब्रह्मास्त्रम् मतमुच्यते यस्य सन्धानमात्रेण प्रणश्यति नान्यः पन्था त्यक्त्वा सुशासनाय विद्यते तस्मान परिहार्येर्ते मतम प्रयच्छ भारत प्रजानां सर्वधर्मेशु सर्वोपरिमतम् मतम् मतदानात् परं श्रेयो जनताया न विद्यते नेता कोऽर्हश्च को नर्ह सम्यगेतत् विचिन्तय ततो मताय युज्यस्व नैवम् दोषमवाप्स्यसि याति मतप्रयोगेण लोकतन्त्रम् समुन्नीतम् तस्मादुत्तिष्ठवत्स त्वम् मथाय कृतनिश्चयः त्वम् मथाय कृतनिश्चयः त्वम् मथाय कृतनिश्चयः